అందరికీ నమస్సుమాంజలులు. స్తోత్ర కథనమునకు స్వాగతము. శ్రీ లలితా విశిష్ట అష్టోత్తర శతనామావళి. శ్రీ లలితాదేవి విశిష్ట అష్టోత్తర శతనామావళి చదివితే ఊరట, మనశ్శాంతి, అమ్మవారిని స్వయంగా చూసిన ఆనందం, అనుభూతి కలుగుతుంది. ఆవిడ నివసించే ప్రదేశం మొదటి నామంలోనే ఓం రజతాచల శృంగాంగ్రమధ్యస్థాయై నమో నమః. వెండి కొండపై విలసిల్లిన దేవి నమో నమః అని తెలుపుతుంది. అమ్మ ఏ వంశంలో కాలు పెట్టిందో అది రెండవ నామమై హిమాచల మహావంశ పావనాయై నమో నమః. హిమాచల వెండి కొండలపై శంకరుని భార్యగా ఆ వంశాన్ని పావనం చేసిన అమ్మగా పిలువబడుతుంది. మూడవ నామం శివపార్వతుల అర్ధనారీశ్వర స్వరూపాన్ని చూపిస్తుంది. ఆ తరువాతి నామాలు అమ్మ సౌందర్యాన్ని తెలుపుతాయి. లలితాదేవి రూపం ప్రతి నామంలో అద్భుతంగా వర్ణింపబడి అమ్మ అందమైన రూపాన్ని మన కన్నుల ముందు ప్రత్యక్షం చేస్తాయి. ఓం సనకాది సమారాధ్య పాదుకాయై నమో నమః అని అమ్మ పాదాలను చివరకు దర్శిస్తాము. ఆ తర్వాతి నామాలు భక్తులపై అమ్మకు గల కరుణను, దయను తెలుపుతాయి. అమ్మ భావనతోనే, అనగా మనము అమ్మ కూర్చి తలంచినంతనే ఎంతో ఆనందాన్ని పొందుతుంది. ఓం భావనామాత్ర సంతుష్ట హృదయాయై నమో నమః. ఓం నామ పారాయణాభీష్ట ఫలదాయై నమో నమః. నామ పారాయణతో మన కోరికలను తీరుస్తుంది, రోగాలను పోగొడుతుంది, మృత్యువును దరిచేరనివ్వదు అమ్మ. జన్మ మృత్యు జరారోగ భంజనాయై నమో నమః. మంగళకరమైన జీవనాన్ని, సౌభాగ్యాన్ని ఇచ్చి స్త్రీల మాంగళ్యాలను కాపాడుతుంది లలిత అమ్మవారు. లలిత అమ్మవారి ఈ నామాలు అత్యంత శక్తివంతమైనవి. అంధకారంలో ఉన్న జీవితంలో వెలుగులు నింపుతుంది దేవీ నామజపం. ఒక్కొక్కసారి ఈ జీవితం చాలా దుర్భరంగా ఉంది, నా వల్ల కాదు అని అనిపిస్తుంది. అలాంటప్పుడు లలితాదేవి విశిష్ట నామాలను వీరభక్తితో జపిస్తే జ్ఞానాన్ని పొందుతాము, జీవనం సుగమం అవుతుంది. ఓం శ్రీ వీరభక్త విజ్ఞాన నిధానాయై నమో నమః. లలితాదేవి విశేష అష్టోత్తర శతనామావళి భక్తితో రోజు పారాయణ చేద్దాము. శ్రీమాత్రే నమః. శ్రీ లలితా విశిష్ట అష్టోత్తర శతనామావళి. ఓం రజతాచల శృంగాంగ్రమధ్యస్థాయై నమో నమః. ఓం హిమాచల మహావంశ పావనాయై నమో నమః. ఓం శంకార్ధాంగ సౌందర్య శరీరాయై నమో నమః. ఓం లసన్మరకత స్వచ్ఛ విగ్రహాయై నమో నమః. ఓం మహాతిశయ సౌందర్య లావణ్యాయై నమో నమః. ఓం శశాంక శేఖర ప్రాణవల్లభాయై నమో నమః. ఓం సదా పంచదశాత్మైక్యస్వరూపాయై నమో నమః. ఓం వజ్రమాణిక్యకటకకిరీటాయై నమో నమః. ఓం కస్తూరీ తిలకోల్లాసినిటాలాయై నమో నమః. ఓం భస్మరేఖాంకితలసన్మస్తకాయై నమో నమః. ఓం వికచాంబోరుహ దళలోచనాయై నమో నమః. ఓం శరచ్చాంపేయ పుష్పభనాసికాయై నమో నమః. ఓం లసత్కాంచన తాటంకయుగళాయై నమో నమః. ఓం మణిదర్పణ సంకాసకపోలాయై నమో నమః. ఓం తాంబూలపూరితస్మేరవదనాయై నమో నమః. ఓం సుపక్వదాడిమీ బీజరదనాయై నమో నమః. ఓం కంబుపూగ సమచ్ఛాయ కందరాయై నమో నమః. ఓం స్థూలముక్తాఫలోదార సుహారాయై నమో నమః. ఓం గిరీశబద్ధమాంగళ్యమంగళాయై నమో నమః. ఓం పద్మపాశాంకుశలసత్కరాబ్జాయై నమో నమః. ఓం పద్మకైరవమందారసుమాలిన్యై నమో నమః. ॐ सुवर्णकुम्भयुग्भागसुकुचायै नमो नमः। ॐ रमणीयचतुर्बाहुसंयुक्तायै नमो नमः। ॐ कनकाङ्गदकेयूरभूषितायै नमो नमः। ॐ बृहत्सौवर्णसौन्दर्यवसनायै नमो नमः। ॐ बृहन्नितम्बविलसज्जघनायै नमो नमः। ॐ सौभाग्यजातशृङ्गारमध्यमायै नमो नमः। ॐ दिव्यभूषणसन्दोहरञ्जितायै नमो नमः। ॐ पारिजातगुणाधिक्यपदाब्जायै नमो नमः। ॐ सुपद्मरागसङ्कासीचरणायै नमो नमः। ॐ कामकोटिमहापद्मपीठस्थायै नमो नमः। ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमो नमः। ॐ सचामररमावाणीराजितायै नमो नमः। ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमो नमः। ॐ भूतेशालिङ्गनोद्भूतपुलकाङ्ग्यै नमो नमः। ॐ अनङ्गजनकापाङ्गवीक्षणायै नमो नमः। ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमो नमः। ॐ शचीमुख्यामरवधूसेवितायै नमो नमः। ॐ लीलाकल्पितब्रह्माण्डमण्डलायै नमो नमः। ॐ अमृतादिमहाशक्तिसंवृतायै नमो नमः। ॐ एकातपत्रसाम्राज्यदायिकायै नमो नमः। ॐ सनकादिसमाराध्यपादुकायै नमो नमः। ॐ देवर्षिभिस्सूयमानवैभवायै नमो नमः। ॐ कलशोद्भवदुर्वासपूजितायै नमो नमः। ॐ मत्तैभवक्त्र षड्वक्त्रवत्सलायै नमो नमः। ॐ चक्रराजमहायन्त्रमध्यवर्तिन्यै नमो नमः। ॐ चिदग्निकुण्डसम्भूतसुदेहायै नमो नमः। ॐ शशाङ्कखण्डसंयुक्तमकुटायै नमो नमः। ॐ मत्तहंसवधूमन्दगमनायै नमो नमः। ॐ वन्दारुजनसन्दोहवन्दितायै नमो नमः। ॐ अन्तर्मुखजनानन्दफलदायै नमो नमः। ॐ पतिव्रताङ्गनाभीष्टफलदायै नमो नमः। ॐ अव्याजकरुणापूरपूरितायै नमो नमः। ॐ नितान्तसच्चिदानन्दसंयुक्तायै नमो नमः। ॐ सहस्रसूर्यसंयुक्तप्रकाशायै नमो नमः। ॐ रत्नचिन्तामणिगृहमध्यस्थायै नमो नमः। ॐ हानिवृद्धिगुणाधिक्यरहितायै नमो नमः। ॐ महापद्माटवीमध्यनिवासायै नमो नमः। ॐ जाग्रत्स्वप्नसुषुप्तीनां साक्षिभूत्यै नमो नमः। ॐ महापापौघपापानां विनाशिन्यै नमो नमः। ॐ दुष्टभीतिमहाभीतिभञ्जनायै नमो नमः। ॐ समस्तहृदयाम्भोजनिलयायै नमो नमः। ॐ अनाहतमहापद्ममन्दिरायै नमो नमः। ॐ सहस्रारसरोजातवासितायै नमो नमः। ॐ पुनरावृत्तिरहितपुरस्तायै नमो नमः। ॐ वाणी गायत्री सावित्री सन्नुतायै नमो नमः। ॐ रमा भूमिसुताराध्यपदाब्जायै नमो नमः। ॐ लोपामुद्रार्चितश्रीमच्छरणायै नमो नमः। ॐ सहस्ररतिसौन्दर्यशरीरायै नमो नमः। ॐ भावनामात्रसन्तुष्टहृदयायै नमो नमः। ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमो नमः। ॐ श्रीलोचनकृतोल्लासफलदायै नमो नमः। ॐ श्रीसुधाब्धिमणिद्वीपमध्यगायै नमो नमः। ॐ दक्षाध्वरविनिर्भेदसाधनायै नमो नमः। ॐ श्रीनाथसोदरीभूतशोभितायै नमो नमः। ॐ चन्द्रशेखरभक्तार्धिभञ्जनायै नमो नमः। ॐ नामपारायणाभीष्टफलदायै नमो नमः। ॐ सृष्टिस्थितितिरोधानसङ्कल्पायै नमो नमः। श्रीषोडशाक्षरीमन्त्रमध्यगायै नमो नमः। ॐ अनाद्यन्तस्वयम्भूतदिव्यमूर्त्यै नमो नमः। ॐ भक्तहंसपरामुख्यवियोगायै नमो नमः। ॐ मातृमण्डलसंयुक्तललितायै नमो नमः। ॐ भण्डदैत्यमहासत्त्वनाशनायै नमो नमः। ॐ क्रूरभण्डशिरच्छेदनिपुणायै नमो नमः। ॐ रक्ताक्षररक्तजिह्वादिशिक्षणायै नमो नमः। ॐ चण्डमुण्डनिशुम्भादिकण्ठनायै नमो नमः। ॐ दात्रच्छतसुराधीशसुखदायै नमो नमः। ॐ महिषासुरदोर्वीर्यनिग्रहायै नमो नमः। ॐ अभ्रकेशमहोत्साहकारणायै नमो नमः। ॐ महेशयुक्तनटनातत्परायै नमो नमः। ॐ निजभर्तृमुखाम्भोजचिन्तनायै नमो नमः। ॐ वृषभध्वजविज्ञानभावनायै नमो नमः। ॐ जन्ममृत्युजरारोगभञ्जनायै नमो नमः। ॐ विधेयमुक्तविज्ञानसिद्धिदायै नमो नमः। ॐ कामक्रोधादिषड्वर्गनाशनायै नमो नमः। ॐ राजराजार्चितपदसरोजायै नमो नमः। ॐ सर्ववेदान्तसंसिद्धसुतत्वायै नमो नमः। ॐ श्रीवीरभक्तविज्ञाननिधानायै नमो नमः। ॐ अशेषदुष्टदनुजसूदनायै नमो नमः। ॐ साक्षात् श्रीदक्षिणामूर्तिमनोज्ञायै नमो नमः। ॐ हयमेधाग्रसम्पूज्य महिमाग्ने नमो नमः। ॐ दक्षप्रजापतिसुतावेशाढ्यायै नमो नमः। ॐ सुमबाणेक्षुकोदण्डमण्डितायै नमो नमः। ॐ नित्ययौवनमङ्गल्यमङ्गलायै नमो नमः। ॐ महादेवसमायुक्तशरीरायै नमो नमः। ॐ महादेव रतोत्सुक्यमहादेव्यै नमो नमः। इति श्रीविशिष्टललिताष्टोत्तरशतनामावलिः। शुभं भवतु। सर्वे जनाः सुखिनो भवन्तु।